भारतीय दिगंबर जैन त्रियोग आश्रम में विराजमान हैं मूलनायक श्री 1008 आदिनाथ भगवान की अति मनोज्ञ एवं अतिशयकारी प्रतिमा। माना जाता है कि भगवान की इस पुण्य छवि के दर्शन मात्र से ही भक्तों के सभी कष्ट दूर हो जाते हैं और उनकी सभी मनोकामनाएं पूर्ण हो जाती हैं। यहाँ आने वाले दर्शनार्थियों के ठहरने के लिए सभी सुविधाओं से युक्त आवास की उत्तम व्यवस्था है। परम पूज्य स्थविराचार्य श्री 108 संभव सागर जी गुरुदेव एवं परम पूज्य बालाचार्य श्री 108 मोक्ष सागर जी महाराज के पावन सानिध्य एवं परम पूज्य गणनी आरिका श्री 105 पुनीत चैतन्य मती माता जी के मंगल निर्देशन में यहाँ प्रतिदिन भक्तामर बीजाक्षर मंत्रों के साथ होने वाली भगवान की अभिषेक शांति धारा में आप भी सम्मिलित होकर अपना कल्याण करें। निवेदक श्री भारतीय दिगंबर जैन त्रियोग आश्रम कमेटी, अधिष्ठाता श्री प्रदीप भैया, अध्यक्ष श्री नरेंद्र कुमार जैन गुड़गांव, कोषाध्यक्ष श्री पदम सेठी ठाणे मुंबई। आं ह्रीं श्रीं क्लीं ऐं अरं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमरते भगवते श्रीमते पवित्र जलेनाभिषेक करोमि स्वाहा। ॐ नमः सिद्धेभ्य, ॐ नमः सिद्धेभ्यः, सिद्धेभ्यः नमः। ॐ ह्रीं श्रीं क्लीं ऐं अरं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते। ॐ ह्रीं क्रम अस्माकं शांतिधारा देखने वाले करने वाले सर्व भक्त जन मुनि हरिका श्रावक चतुर्थ संघर्ष मम पापा दिवस पापम खंडे खंडे जय जय the the पच पच पाचे पाचे अम नम रंजां जीं श्रीं हं सं दं वा पः क्षां क्षीं शुं शैं शं शं शा श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रैं रं रं ह्रा द्रां द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते ठ ठ अस्माकं सिद्धिरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एम अस्माकं कार्यसिद्धितं सर्वविघ्न निवारणं श्रीमद्भगवत सर्वज्ञ परमेश्वरी परम पवित्र नमो नमः। अस्माकं श्री शांति भट्टारक पाद पद्म प्रसाद सद्धर्म श्री बलायु आरोग्य ईश्वर अभिवृद्धिरस्तु स्वशिष्य परिशिष्य वर्गा प्रसिद्धंतो न। ओम नमर्ते भगवते श्रीमते श्री आदिनाथ तीर्थंकराय पद्म प्रभुपाश्नाथ महावीर चतुर्थ तीर्थंकर दिनेन्द्राय नमो नमः। ओम नमर्ते भगवते प्रक्षिणास्य दोषकल्मषाय दिव्य तेजोमते श्री शांतिनाथाय श्री शांतिनाथ शांतिकराय सर्वविघ्न प्रणाशनाय सर्व रोग अपमृत्यु विनाशनाय सर्व शुभ विनाशनाय सर्वारिष शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रा अस्य उषा नमः। सर्व सेवकानां सर्वविघ्न शांतिं गुरु गुरु तुष्टिं पुष्टिं गुरु गुरु स्वाहा। अस्माकं अतिकामां रतिकामां बलिकामां कृतपापभैरां अग्निवायुभयां स्वशत्रुविघ्नभयां स्वराष्ट्रमारीं सर्कुरुवेताल साकिन डाकिनी भयानी सर्ववेदनीयां सर्वमोहनीयां स्वराष्ट्रमारीं अस्माकं अशुभकर्मजनित दुःखानि दूषजनकृतान् मन्त्रतन्त्र दृष्टिमसि चलसित दोषान् सर्वदुष्ट देवदानव वीर नर नारायण श्री योगिनीकृत दोषान् सर्वाशकुल नागजनित विषभयानि सर्व सार्वजंग वृषिक सर्वाधिकृत दोषान् सर्वश्यांश प्राधिकृत दोषान् परशत्रुकोश मानचटन विदेशन मौन वशीकरणाधिकृत दोषान्। ॐ ह्रीं अश्वभयं चक्र विक्रम शत्रुतेजबलै शरीर शान्ति सर्जीवानन्दनां सर्जनानन्दनां सर्वभव्यानन्दनां सर्गोकुलानन्दनां सर्राजानन्दनां सर्ग्रामनगर केटकरवट मठ पद्ममुख शोभानन्दनां सर्वानन्दनां यशुगं दिश लोकेषु व्याधिविषणवर्जितम् अभयं क्षेम आरोग्यं स्वस्तिरस्तु वेदते श्री शान्तिरस्तु श्रीमस्तु जयोस्तु नितम् आरोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगतधनादि सदा सन्तु सद्धर्म श्री बलाय आरोग्य ईश्वर अभिवृद्धिरस्तु। ओम ह्रीं नमः नमः सर्वशेखानां सर्वशान्तिं तुष्टिं पुष्टिं सर्वकार्यसिद्धिं च कुरु कुरु स्वाहा। ओम ह्रीं श्री पार्श्वनाथाय धनेन्द्र पद्माति सहिताय ठमलार्यो स्मै स्मो स्मै स्म कालीकुंड दंड स्वामी नतुल बल वीर परिक्रमाय अस्माकं सर्व सेवकानां शांतिधारा देखने वाले करने वाले सर्व भक्त जनानां मुनि हरिका श्राव चतुर्थ संघर्ष सर्वविघ्न शांतिताम् अस्माकं सर्वस्य दीपा प्रमोद वीरेंद्र हरिद सुरत सांगना प्रज्ञान ज्ञानवी दिल्ली परेश शांतिलाल बेचद रत्ना बेंदी मुंबई कमलादेवी कल्पना मनीष महेंद्र चेतन अंकेर अंकुर मिष्टी सबलावता लंदन सरी दिलीप सरिता अनिमेषा दुर्गापुर पवन सेमी ऋषभ दिल्ली महेंद्र शशि राहुल नेहा हार्दिका निकिता गौरव प्रियंका सुमित्रा महावीर सबड़ा सपर्य डिमापुर नागालैंड पदम सुमन आकाश दीक्षा लालानी रायपुर सुशील रेणु अर्पिता वर्णिन अनुषा शिवरचिता गाजियाबाद दिल्ली श्रीमती राजकुमारी ऋतु अक्षत शैलजाकृति जैन लोहाणे कोलकाता शशांग राजश्री ऋषभ ऋषिका किशोर जैन सुमन शबलावत पाटणी मनोज रंजनी शैलेश वर्धमान कुंज आनंद डिम्पला अनुष्का पांड्या कोलकाता शिल्पा जयस दोषी गुरुभक्ता मुंबई सपरिवारस्य श्री सर्वविघ्न अनल आशा गंगवाल पटना सभे सिद्धार्थ आकांक्षा सुधीर कुमार अलका। सपरे सापड महेश कुमार प्रेमलता राजीव परिधी आश्वी पाटोदी इंदोर अशोक पाटोदी सपरे लाडादेवी वीरेंद्र बिना देवेश सपरे कीर्ति सुमित खुशबू गुवाहाटी सरसो नीला निशा रुचा वर्ण पटना डॉक्टर दीपा प्रमोद वीरेंद्र हरेंद्र स्तुति सारचा ज्ञानवी दिल्ली शांतीलाल बेचदास रत्ना कमलादेवी कल्पना मनीष महेंद्र चेतन अंकुर मिष्टी चबलावत दिलीप सरिता अनिमेष दुर्गापुर पवन सीमा ऋषभ दिल्ली महेंद्र शशी राहुल हेरा हार्दिक सर प्रियंका शेट्टीचा प्रेसा सुमित्रा महावीर साम्राज्य परिवार डिमापूर पदम सुमन आकाश दीक्षा लालवीर सुशील रेणू अर्पिता वनिता अनुदा ऋतिका अलिशा गाजियाबाद श्रीमती राजकुमारी सपरिवार सुनील सुमन जुही सपरिवार सचिन सोनम आदित्य अनुपम चंदाबाई अतिशय परिवार पुष्पादेवी अनिल सुमन सुनील समता नीतू अर्चना मनीषा मोनिका चरण रायपूर संजय शेपाली निपुण अक्षिता सहा मुंबई ताराचंद सुनीता अंतर हिमासी कार्तिका गुवाहाटी ज्योती राजीव सूरज सारंग जोशी परिणा पुणे पुष्पादेवी कमलजी विनीता आकाश अंकिता सपरिवार पद्मावती ज्वेलर्स कोलकाता सपरे जगदीश ममता मयंक सोनम सिद्धमत्तु प्रेम कोलकाता अनिल अमित शशांक प्रीती तरुण अनुकंपा आलोक सीता दुर्गापूर सपरिवार अशोक सुषमा आशिष ज्योतिर्भविक शोगानी सपरिवार सोहित शिखा जैन सपरिवार गोरखपुर शुभम पवन कुमार रेणु प्रियंका वडसा बडजात्य हावड़ा परम पवन सरोज पूनम सोनम सपना आदि सलोनी धार्मिक घुंगरूवाले सपरे आशिष गुंगुला सपरिवार पुष्पा शेट्टी परिवार सर्व संतोष ललिता शेट्टी सपरिवार सर प्रदीप आकांक्षा दीपा मोनिका नीलिमा सर आशादुर्ग शांतताम कमल टंग्या सर्व आशादुर्ग शांतताम जगदीश मधु सर विघ्नद शांतताम रंजना गुलाबचंद सर विघ्नद मुकेश निखोल अलकेश सपरिवार विघ्नद बीना छिंदवाड़ा सपरिवार विघ्नद जितू राजेंद्र सपरिवार विघ्नद शांत्यताम हिरो आनंद सपरिवार शांतु कुमार सपरिवार समर्थ वीरेंद्र सपरिवार विघ्नद शांत्यताम सर्व सर्वविघ्न निवारणताम सर्व कार्यसिद्ध मम त्रियोगाश्रम स्थाने संभव सागर पूर्णतया आरोग्य प्रत्यतम साकिनी आदि भयोषण गुरु गुरु आत्मविद्याम रक्ष परविद्याम छिंद छिंद भिंद भिंद रूम फट स्वा ओम ह्रीं श्रीं श्रीं हंसाणम हर्यन्ताणं नमः सिद्धाणं नमः ऐर्याणं जानमलेश्वरस्वामिनम् ओम ह्रीं श्रीं क्लीं श्री आदिनाथ जिनेन्द्रेभ्यो नमो नमः स्वाहा। ओम श्री शांतिनाथ जगत शांतिकर अस्माकं श्री शांतिं गुरु गुरु स्वाहा। ओम श्री कमठोपति श्री पार्श्वनाथ जिनेन्द्रेभ्यो नमो नमः स्वाहा। ओम ह्रीं श्री महावीर स्वामी जिनेन्द्रेभ्यो नमः जलफलादि सर्व विघ्न शांतिं कुरु गुरु स्वाहा। ओम ह्रीं श्रीं चतुर्विशि चैतन्य जिनेन्द्रेभ्यो नमो नमः स्वाहा। सम्पूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्र। ओम ह्रीं ह्रूं आचार्य श्री शंभु सर बालाचार्य मुनि समय सागर समस्त साधु संघ के चरण में 12 नमस्कार जलफलादि हरिकम निर्पामि ते स्वाहा। चलते हैं, महावीर भगवान के निर्वाण महोत्सव का शुभ अवसर आ रहा है। आचार्य कहते हैं हमारा भारत देश त्योहारों का देश है, पर्वों का देश है। अनेकों अनेकों धर्मावलंबी इन पर्वों के माध्यम से अनेकों अनेकों पर्व का आयोजन करके उत्साहपूर्वक पर्व मनाते हैं। उसी पर्वों में हमारे एक दीपावली पर्व भी है। ये दीपावली पर्व प्रकाशमय पर्व माना जाता है, प्रकाश को देने वाला पर्व माना जाता है। हम अनेकों बार इस दीपावली पर्व को तो मनाते आए, बाहर का दीपक जलाया, परंतु हमारे अंदर तिमिर पड़ा, अंधकार, मिथ्या अंधकार पड़ा है, उसकी तरफ हमें दृष्टि नहीं है। तो आचार्य कहते हैं ये दीपावली पर्व बाहर के अंधकार नहीं, अंतरंग के अंधकार जो भव भवों से हमारे साथ में है और आत्मा को भटका रहा है, वो अंधकार को दूर करने के लिए ये दीपावली पर्व आता है। इसलिए कहने का तात्पर्य, हमारा ये शरीर एक रथ है, शरीर एक रथ है, उसमें हमारा जो आत्मा है, जीव आत्मा, उसमें सवार हुआ है और उसके ऊपर सवार करके मन हमारा पांचों इंद्रिय का जो घोड़ा है उसको चलाने में, नियंत्रण करने में हमारा मन उसके ऊपर विराजमान है। तो ये उसके सारथी, उस रथ का सारथी है बुद्धि, हमारा उस रथ का सारथी है। यदि हमारा बुद्धि मन पूर्वक चलेगा तो हम विवेकहीन हो जाएंगे, क्योंकि ये मन हमारे बुद्धि को विवेकहीन करके मिथ्या अंधकार में भटकाता है।